सहस्रमम्बिके सञ्चिन्त्यानुत्तमम् स्तोत्रम् सर्वेषाम् सर्वसिद्धिदम् नटेश नाम सहस्रमुक्तवानस्मि विष्णवे तेन जित्वा सुरान् सर्वान् ररक्ष सकलम् जगति सार्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम सहस्रमम्बिके पठनान्मननाद्यस्य नृत्यम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणु हे देवी नाम सहस्रमुत्तमम् ॐ अस्य श्रीनटेश सहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता ॐ श्रीशिवाय नमः।